तदिन्द्रेण जयत सहध्वं युधो नर इकुवस्ते न वृषणा स इकुवस्ते सनिखङ्गैर्वसे सगुं सृष्टा स युध इन्द्रो गणेन सगुं सृष्टा सोमपाबाहु सद्युग्रधन् प्रतिहिताभिरस्ता बृहस्पते परिदीया रथेन रक्षोहां मित्राम् अपबाधमानः प्रभञ्जन् सेनाः प्रमृणो जुधा जयन्नस्माकमेधवितारदानां मा बलविज्ञायस्तविरः प्रवीरः शश्वान्वाजे सहमान उग्रः अभिवीरो अभिशत्वा शहुजा जैत्रमिन्द्ररथमा तिष्ठगोवित गोत्रविदङ्गो विदं वज्रवा जयन्तमद्म प्रमृणन्तमोजसा इव पुंसजाता अनुवीरयध्वमिन्द्र पुंसकायो अनुषकुम्रवध्वम् अविगोत्राणि सहसा गाहमानोदयो वीरः शतमन्युरेन्द्रः शवनः वृतनागाढयुद्यो अस्माकपुंसेन अवतु प्रयत्सो इन्द्र आशानीता बृहस्पतिर्दक्षिणायज्ञः पुरयेतु सोमः देवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्त्वग्रह्म इन्द्रस्य वृषणो वरुणस्य राज्ञ आदित्यानां मरुतागुं सर्ध उरम् महामनसां भुवनच्यवानाङ्गोखो देवानां जयतामुदस्तात् ऊर्ध्वरिघयमघमन्नायुधानि सत्त्वनामामकानामनागुंषे उद्दत्रहन्वाजिना वाजिना निद्रधानां जयतां जन्तु घोषाः अस्माकमिन्द्रः स्मृते कुद्वजे कुष्माकाङ्क्षा इह वस्ता जयन्तो अस्माकं वीरा उत्तरे भवन्तु स्मामुदेवा अवताह वेको अमेकां चित्तं प्रतिलोभयन्ते गृहाणाङ्गान्यवै परेः अभिप्रेहि निर्दहसुसौकैरन्धे नामित्रास्तमशाशचन्तां मा अवसृष्टा परापतसरभ्ये ब्रह्मशगुंसिते गच्छामित्रान् प्रपद्य स्वमामीखाङ्कं जनो शिखः प्रेता जयता